नमो नमः। गतदिवसे अस्माभिः सिद्धान्तकौमुद्याः मङ्गलाचरणविषये मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इति विषये पर्यालोचितं चर्चितं च। अद्य मङ्गलाचरणानन्तरं भट्टोजीदीक्षितः स्वसिद्धान्तकौमुद्यां वर्णसमाम्नायस्य पाठं करोति। तत् वर्णसमाम्नायः सः वर्णसमाम्नायः ऐ उण् ऋल् ऋक् ए ओङ् ऐ औच् हैवरट् लण् यमगणनं झभञ् घढधस् जब गडदस् ख फ छ ठ थ च ट तव कपय सससर हल इति 14 सूत्ररूपेण वर्तते। इदानीम् एतत् 14 सूत्रं कुतः लब्धं वर्तते इत्यस्मिन् विषये तत्र नैकविधप्रमाणानि तत्र उक्तानि वर्तन्ते। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् ऊर्ध्धर्तु कामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम् इत्यादि। अतः वर्णसमाम्नायं तत्र प्रतिपाद्य पुनः अस्य वर्णसमाम्नायस्य विषये तादृशं तदनुगुणम् एव नृत्तावसाने इत्यादि अनुगुणम् एव भट्टोजीदीक्षितः अस्य वर्णसमाम्नायस्य परिचयं कारयति। तदा कथयति प्रथमः परिचयः अस्य वर्णसमाम्नायस्य वर्तते माहेश्वराणि इति। माहेश्वराणि सूत्राणि सूत्राणि अत्र विशेष्य पदं वर्तते, तस्य विशेषणपदं वर्तते माहेश्वराणि। अर्थात् माहेश्वराणि इति पदं महेश्वरः शङ्करः शिवः तत आगतः इत्यस्मात् सूत्रात् तत्र अण् प्रत्ययः भवति। तो महेश्वर शब्दात् अण् प्रत्ययः, तदा तत्र णकारस्य संज्ञा तद्धितेष्वचामादेः इत्यनेन आदियच वृद्धिः माहेश्वर इति पदं भवति। तत्र सूत्र इति विशेष्य पद सूत्रम् इति विशेष्य पदस्य एतत् विशेषणपदं वर्तते। अतएव तदनुगुणम् एव अत्रापि बहुवचनान्तं कृत्वा माहेश्वराणि इति पदं जातम्। अर्थात् सूत्राणि कीदृशानि सन्ति तदा कथयति माहेश्वराणि सूत्राणि इमानि सन्ति। द्वितीयः तत्र परिचयः तत्र अस्य विषये वर्णसमाम्नायस्य विषये द्वितीयक्रमे वदति। येषां तत्र वर्णानाम् अपरं वैशिष्ट्यं किं वर्तते तदा कथयति येषामन्त्या इतः एते ये वर्णाः सन्ति इमानि तत्र सूत्राणि वर्तन्ते। एतेषाम् अन्त्यः यः वर्णः भवति स इतसंज्ञकः भवति। ततः पूर्वम् अस्य वर्णस्य प्रयोजनविषये वदति। अस्य वर्णस्य अथवा अस्य वर्णसमाम्नायस्य प्रयोजनं किं वर्तते, किमर्थं तत्र अयं वर्णसमाम्नायः वर्तते, तदा वदति अणादिसंज्ञार्थानि। अर्थात् इति माहेश्वराणि, प्रथमं माहेश्वराणि इति सूत्राणि इत्यस्य विशेषणपदं। द्वितीयक्रमे वदति अस्य सूत्रस्य प्रयोजनं किं वर्तते, एतेषां वर्णानां प्रयोजनं किं वर्तते, तदा कथयति अणादिसंज्ञार्थानि। द्वितीयः परिचयः वर्तते अणादिसंज्ञार्थानि। इमानि 14 सूत्राणि अणादिसंज्ञार्थानि वर्तन्ते। अणादिसंज्ञार्थानि इत्युक्ते अणादिप्रत्याहाराः वर्तन्ते। तेषां प्रत्याहाराणां सिद्धिः तत्र एभिः सूत्रैः एव संजायते। अतएव अस्य वर्णसमाम्नायस्य द्वितीयः परिचयः वर्तते यत् अणादिसंज्ञार्थानि। पुनः कथयति अणादिसंज्ञानां सिद्धिः कथं भवति तज्जिज्ञासायां वदति। येषामन्त्या इतः एतेषां सूत्राणाम्
अन्त्यवर्णः इत्संज्ञकः भवति। अतएव इत्संज्ञकत्वे सति अत्र अणादि प्रत्याहाराणां सिद्धिर्भवति। पुनः अग्रे तत्र वदति यथा येषाम् अन्त्यवर्णानाम् इत्संज्ञा भवति तथैव लणसूत्रे अकारश्च। लणसूत्रे अर्थात् लकारोत्तरवर्ती यः अकारः वर्तते तस्यापि तस्य अकारस्यापि तत्र इत् संज्ञा भवति। तेन र प्रत्याहार सिद्धिः भवति इति अग्रे परिचर्चा गमिष्यति। पुनः अग्रे वदति तत्र ह य वर ल यम गण न इत्यादि ये व्यञ्जनवर्णाः सन्ति तेषु व्यञ्जनवर्णेषु अकारः संश्लिष्टः वर्तते। एतेषाम् अकाराणां प्रयोजनं किं वर्तते तद्विषये वदति। हकारादिषु अकारः उच्चारणार्थः। हकारादिषु हकारादिषु यः अकारः वर्णः वर्तते सः उच्चारणार्थः वर्तते। यतोहि व्यञ्जनस्य उच्चारणम् अचं विना भवितुं नार्हति। अतएव अत्र अकारस्य संश्लेषः वर्तते, अकारस्य संयोगः वर्तते। येन तत्र हकारादि व्यञ्जनवर्णानां सुबोधतया उच्चारणं सम्यक्तया सम्यक् रूपेण उच्चारणं भवेत् इति। अग्रे येषाम् अन्त्यायितः हकारादिषु अकारः उच्चारणार्थः इति तत्र परिचयः जातः। इदानीं तत्र भगवता भाष्यकारेण पञ्चमहावाक्यम् उक्तं। वर्णानाम् उपदेशः उपदेशोत्तरकाला इत्संज्ञा, इत्संज्ञोत्तरकालः प्रत्याहारः, प्रत्याहारोत्तरकाला सवर्णसंज्ञा, तदुत्तरम् अनुदित इत्यनेन शास्त्रेण सवर्णानां ग्रहणं भवति न स्वस्मिन् नापि स्वाङ्गे। एतत् पञ्चमहावाक्यम् अधिकृत्य अत्र वर्णानाम् उपदेशः जातः। उपदेशोत्तरकाला इत्संज्ञायाः प्रकरणम् आगच्छति। तो इत्संज्ञायाः यदा प्रकरणम् आगच्छति तदा इत्संज्ञा विधायक शास्त्रस्य हलन्त्यम् इत्यस्य स्मरणं भवति। अर्थात् हलन्त्यम् इति शास्त्रम् आगच्छति। वाक्यार्थज्ञाने पदार्थज्ञानस्य कारणता भवति। अतएव हलन्त्यम् इति इत्यस्य सूत्रस्य ज्ञानं तावत् न भविष्यति यावत् अत्र आगतानां पदानां ज्ञानं न भवेत्। तो हलन्त्यम् इति सूत्रं वर्तते। अत्र तत्र आगतानि समागतानि पदानि कानि सन्ति तदा कथयति उपदेशे अन्त्यं हलित स्यात् इति तत्र सूत्रार्थः वर्तते। तो उपदेश पदार्थः कः? तो उपदेशे जनुनासिक इति शास्त्रम् एतत् पूर्वतनं शास्त्रं वर्तते। तत्र उपदेशपदस्य ज्ञानं जातं यत् उपदेश आद्योच्चारणं भट्टोजी दीक्षित मते। पुनः अन्त्यं यस्मात् पूर्वः अस्ति परः नास्ति सः अन्त्यः। तो अन्त्य पदार्थोऽपि ज्ञातः। उपदेशे अन्त्यं हल पदार्थः वर्तते। हल अत्र प्रत्याहारः वर्तते। प्रत्याहारस्य ज्ञानम् अर्थात् प्रत्याहार संज्ञा विधायकं शास्त्रम् आदिरन्तेन सहेता इति शास्त्रं वर्तते। अतएव आदिरन्तेन सहेता इति शास्त्रं विना हल प्रत्याहारस्य ज्ञानं भवितुं नार्हति। अत्र कैश्चिद् उच्यते यत् हल इति चतुर्दश यत् शास्त्रं वर्तते सूत्रं वर्तते तत्र सससर हल इत्यस्यैव ग्रहणं स्यात् चेत् का हानिः? तदा अत्र उच्यते यदि हल इति चतुर्दश सूत्रस्य ग्रहणं हलन्त्यम् इत्यस्मिन् सूत्रे क्रियते चेत् हल इत्यनयोः द्वयोः वर्णयोः एव इत्संज्ञा भविष्यति। यदि द्वयोः वर्णयोः एव इत्संज्ञा भविष्यति चेत् न विभक्तौ तुस्मा इति निषेधक शास्त्रं व्यर्थं भविष्यति। यतोहि प्राप्तौ सत्यां निषेधः। अत्र तु प्राप्तिरेव नास्ति। यतोहि तत्र ह ल इत्यनयोः वर्णयोः एव इत्संज्ञा
संप्राप्ता वर्तते तदा न विभक्तौ तस्मा विभक्तिस्थाः तवर्गसकारमकाराः इति संज्ञकाः न भवन्ति इति कृत्वा निषेधकं शास्त्रं यद्वर्तते तत्शास्त्रं तत्र व्यर्थं भविष्यति। अतएव तत्शास्त्र सार्थक्याय अत्र हल पदेन हल प्रत्याहारः एव अंगीकर्तव्यः। हल प्रत्याहारस्य ज्ञानं कथं भविष्यति? आदिरन्तेन सहेता इति शास्त्रेण भविष्यति चेत् आदिरन्तेन सहेता इति शास्त्र इति तत्र शास्त्रापेक्षितं हल पदार्थस्य ज्ञानं वर्तते। तत्र आदिरन्तेन सहेता इति शास्त्रं तदा आदिरन्तेन सहेता इति शास्त्रेण ज्ञानं भवेत् हल पदार्थस्य तदा तत्र यदि गच्छामश्चेत् आदिरन्तेन सहेता इत्यत्रापि वाक्यार्थ ज्ञाने पदार्थ ज्ञानस्य कारणता भविष्यति। आदिरन्तेन सहेता इत्यत्र पदानि कानि सन्ति तदा कथयति अन्तेन इता सह आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। अन्तेन इता सह आदिः अन्त्य पदार्थः ज्ञातः वर्तते यस्मात् परः नास्ति पूर्वः अस्ति सः अन्त्यः। इत पदार्थः तो इत पदार्थः तत्र अज्ञातः वर्तते यतोहि इत पदार्थस्य बोधकः हलन्त्यम् इति शास्त्रं वर्तते। हल पदार्थस्य बोधकः आदिरन्तेन सहेता इति शास्त्रं वर्तते। अतएव हल पदार्थस्य ज्ञानम् आदिरन्तेन सहेता इति सूत्राधीनम् इत पदार्थस्य ज्ञानं हलन्त्यम् इति सूत्राधीनम्। अतएव अत्र अन्योन्याश्रयः आगच्छति। अन्योन्याश्रयो नाम परस्पर सापेक्षत्वमिति परस्परापेक्षितत्वमिति। तस्यैव तत्र शब्दान्तरेण स्वज्ञप्त्यधीन ज्ञप्त्यधीन ज्ञप्तिकत्वम् अन्योन्याश्रयत्वमिति। अन्योन्याश्रय विषये शास्त्रकाराः वदन्ति अन्योन्याश्रयः दोषः त्रिषु स्थलेषु समायाति। उत्पत्तौ ज्ञप्तौ स्थितौ। उत्पत्तौ यथा पूर्वं बीजं वर्तते वृक्षः वा, यदि बीजं न भविष्यति वृक्षः कथं? यदि वृक्षः भविष्यति बीजं विना कथं भविष्यति? अथवा कुक्कुटाण्डं वर्तते अथवा कुक्कुटी वर्तते पूर्वं कुक्कुटाण्डं वर्तते अथवा पूर्वा कुक्कुटी वर्तते। यदि कुक्कुटी पूर्वा वर्तते चेत् तत्र कुक्कुटाण्डं विना कुक्कुटी कथं? यदि कुक्कुटाण्डं पूर्वं वर्तते चेत् कुक्कुटी विना कुक्कुटाण्डं कथं? अनेन प्रकारेण तत्र उत्पत्तौ अन्योन्याश्रयः आगच्छति तथैव तत्र स्थितौ अपि आगच्छति अन्योन्याश्रयः। स्थितौ कथं? तदा कथयति जलाधारा पृथिवी वर्तते अथवा तत्र जलाधारा पृथिवी अथवा पृथिव्याः आधारं जलं वर्तते। यतोहि एतत् तत्र परिचर्चा वर्तते जले निमग्ना इयं पृथिवी वर्तते। तो तदा तत्र आगच्छति यत् जले निमग्ना इयं पृथिवी वर्तते अथवा पृथिव्याम् इदं जलं वर्तते। तो अनेन प्रकारेण स्थितौ अपि अन्योन्याश्रयः आगच्छति तथैव ज्ञप्तौ आगच्छति। यथा ज्ञप्तौ अत्र यत् हल पदार्थस्य ज्ञानं आदिरन्तेन सहेता इति सूत्राधीनं इत पदार्थस्य ज्ञानं हलन्त्यम् इति सूत्राधीनम्। अतएव उभयोर्मध्ये अन्योन्याश्रयः आगच्छति। यद्यपि अत्र शास्त्रकाराः वदन्ति यत् भाष्यकारः अपि वदति अन्योन्याश्रयाणि कार्याणि न प्रथन्ते, तथापि यत् कार्यस्य बाधकः तत्र अन्योन्याश्रयः वर्तते सः कार्यस्य बाधकः अन्योन्याश्रयः द्विविधेषु स्थलेषु द्वयोः एव स्थलयोः भवति। अर्थात् ज्ञप्तौ बाधकः भवति अन्योन्याश्रयः अथ च उत्पत्तौ बाधकः भवति, स्थितौ बाधकः नास्ति इति शास्त्रकारैः उच्यते। अस्तु, ज्ञप्तौ तु बाधकः वर्तते। तो ज्ञप्तौ बाधकः वर्तते
अतः कथम अस्य अन्योन्याश्रय दोषस्य परिहारो भविष्यति इति तत्र एकः महान् प्रश्नः संजायते। तत्र एका महान् विचिकित्सा तत्र संजायते। तस्याः विचिकित्सायाः शङ्कायाः निवारणार्थं भट्टोजी दीक्षितैः तत्र सूत्रस्य आवृत्तिः कृता इति। हलन्त्यम् इति आवृत्तभूतं यत् हलन्त्यं शास्त्रं वर्तते तत्र हलि अन्त्यं हलन्त्यम् इति समासः तैः अंगीकृतः। यद्यपि प्रौढमनोरमायाम् अस्य विवेचनं वर्तते यत् षष्ठी तत्पुरुषः एव भवेत्, सप्तमी तत्पुरुषः नोचितः इति, तथापि सिद्धान्त कौमुद्यनुसारम् अत्र हलि अन्त्यं हलन्त्यम् इति वर्तते। सूत्रार्थः भवति हल इति सूत्रे अन्त्यम् इति स्यात्। हल इत्यस्मिन् सूत्रे अर्थात् हल चतुर्दश यत् शास्त्रं वर्तते, चतुर्दश यत् सूत्रं वर्णसमाम्नायस्थं चतुर्दश सूत्रं यद् वर्तते तस्य अन्त्यस्य लकारस्य इत् संज्ञा भवति। इत् संज्ञायां सत्याम् आदिरन्तेन सहेता इत्यनेन शास्त्रेण अन्त्यैत भवति लकारः, तत्सहित आदिवर्णः भवति हल इति। मध्यगामिनः वर्णाः भवन्ति य वर ल यम गण न झ भ घ ढ ध ज ब ग ड द ख फ छ ठ थ च ट त क प स स ह स्वकीयस्यापि अर्थात् हकारस्यापि तत्र बोधः भवति। एतेन हल पदार्थस्य ज्ञानं भवति। हल पदार्थ ज्ञानानन्तरं यत् पाणिनिना कृतं, भगवता पाणिनिना कृतं यत् हलन्त्यं शास्त्रं वर्तते तस्य शास्त्रस्य तत्र शाब्दबोधः सुतरां सिद्ध्यति। यतोहि तदा हल पदार्थस्य ज्ञानं भवति। हलन्त्यम् अन्त्यं हल इत्संज्ञकः भवति। अन्त्यं हल पदार्थः ज्ञातः वर्तते। या हल इत्युक्ते व्यञ्जन पदार्थः। अन्ते यदि व्यञ्जन पदार्थः भवेत् चेत् तस्य इत् संज्ञा भवति। अनेन प्रकारेण सर्वत्र इत् संज्ञायाः सिद्धिः भवति। इत् संज्ञायां सत्यां समेषां प्रत्याहाराणाम् आदिरन्तेन सहेता इत्यनेन शास्त्रेण सिद्धिर्भवति। अनेन प्रकारेण तत्र अन्योन्याश्रय दोषस्य परिहारः भट्टोजी दीक्षितैः सिद्धान्त कौमुद्यां तत्र कृतः। तदनन्तरं तत्र प्रौढमनोरमायां तु अपरमपि तत्र परिहारस्य अपरोऽपि उपायः प्रदर्शितः। तद्विषये यदा वयं प्रौढमनोरमां पठामः चेत् चर्चयामः। अद्य एतावदेव इति तत्र उक्त्वा तत्र विरमामः। नमामश्च।